बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवते एकादश स्कंधे अथ त्रयोविंशो अध्यायः। श्री बादरायणीर् उवाच। स एव मा संसित उद्धवेन भागवतमुख्येन दाशार्हमुख्याः सभाजयन् भृत्यवचो मुकुन्दः तमा बभासे श्रवणीय वीर्यः। श्री भगवान उवाच। बार्हस्पत्य स वै नात्र साधुर्वै दुर्जनैरितैः दुरुक्तैर्भिन्नमात्मानं यः समाधातुमीश्वरः न तथा तप्यते विद्धः पुमान् बाणैः सुमर्मगैः यथा तुदन्ति मर्मस्था यशतां परुषेशवः कथयन्ति महत् पुण्यम् इतिहासमिहोद्धव तमहं वर्णयिष्यामि निबोधसु समाहितः। केनचिद् भिक्षुणा गीतं परिभूतेन दुर्जनैः स्मर्ता धृतियुक्तेन विपाकं निजकर्मणाम् अवन्ति सुद्विजः कश्चिद् आसीदाढयतमः श्रिया वार्तावृत्तिः कदर्यस्तु कामी लुब्धोति कोपनः ज्ञातयोतिथयस्तस्य वाङ्मात्रेणापि नार्चिताः शून्यावशथ आत्मापि काले कामैर्नर्चितः दुःशीलस्य कदर्यस्य द्रुह्यन्ते पुत्रबान्धवाः दारादुहितरो भृत्या विषण्णानाचरन् प्रियं तस्यैवं यक्षुवित्तस्य च्युतस्योभयलोकतः धर्मकामविहीनस्य चुक्रुधुः पञ्चभागिनः तद्वध्यानविष्टस्त पुण्यस्कन्धस्य भूरिद अर्थोऽप्यगच्छन्निधनं बाह्वायासपरिश्रमः ज्ञातयो जग्रहुः किञ्चिद् दस्यो उद्धव दैवतः कालतः किञ्चिद् ब्रह्मबन्धोर्नृपार्थिवात् स एवं द्रविणे नष्टे धर्मकामविवर्जितः उपेक्षितश्च स्वजनैश्चिन्तामापदुरत्ययां तस्यैवं ध्यायतो दीर्घं नष्टरायस्तपस्विनः खिद्यतो बाष्पकण्ठस्य निर्वेदः सुमहानुभूत् स चाहेदमहो कष्टं वृथात्मा मेऽनुतापितः न धर्माय न कामाय यस्यार्थायास ईदृशः प्रायेणार्थाः कदर्याणां न सुखाय कदाचन इह चात्मोपतापाय मृतस्य नरकाय च यशो यशस्विनां शुद्धं श्लाघ्याये गुणिनां गुणाः लोभः स्वल्पोऽपि तान् हन्ति श्वित्रोरूपमिवेशितम् अर्थस्य साधने सिद्धे उत्कर्षे रक्षणे व्यये नाशोपभोग आयासस्त्राश्चिन्ता भ्रमो नृणां स्तेयं हिंसा नृतं दम्भः कामः क्रोधः स्मयो मदः भेदो वैरं विश्वासः संस्पर्धा व्यसनानि च एते पञ्चदशानर्था
ह्यर्थमूलामता नृणां तस्मादनर्थम् अर्थाख्यं श्रेयोर्थी दूरतस्त्यजेत् भिद्यन्ते भ्रातरोदाराः पितरः सुहृदस्तथा एका स्निग्धाः काकिडिना सद्यः सर्वे रयः कृताः अर्थेनाल्पीयसाहेते संरब्धा दीप्तमन्यवः त्यजन्त्यासु स्पृधो घ्नन्ति सहसोत्सृज्य सौहृदम् लब्ध्वा जन्मामरप्रार्थ्यं मानुष्यं तद्विजाग्रतां तदनादृत्य ये स्वार्थं घ्नन्ति यान्त्यशुभां गतिं स्वर्गापवर्गयोर्द्वारं प्राप्य लोकमिमं पुमान् द्रविणे को नु सज्जेत मर्त्योऽनर्थस्य धामनि देवर्षि पितृभूतानि ज्ञातीन् बन्धुश्च भागिनः असंविभज्य चात्मानं यक्षुवित्तः पतत्यधः व्यर्थायार्थे हयावित्तं प्रमत्तस्य वयोबलं कुशला येन सिद्ध्यन्ति जरठः किं नु साधये कस्मात् संक्लिश्यते विद्वान् व्यर्थयार्थे हयाशुकृत कस्यचिन्मायया नूनं लोकोऽयं सुविमोहितः किं धनैर्धनदेवी किं धनैर्धनदैर्वा किं कामैर्वा कामदैरुत मृत्युना ग्रस्यमानस्य कर्मभिर्भूत जन्मदैः नूनं मे भगवांस्तुष्टः सर्वदेव मयो हरिः येन नीतो दशामेतां निर्वेदश्चात्मनः प्लवः सोऽहं कालावशेषेण शोषयिष्यङ्गमात्मनः अप्रमत्तोऽखिलस्वार्थे यदि स्यात् सिद्ध आत्मनि तत्र मामनुमोदेरन् देवास्त्रिभुवनेश्वराः मुहूर्तेन ब्रह्मलोकं खड्वाङ्गः समसाधयत्। श्री भगवान उवाच इत्यभिप्रेत्य मनसा यावन्त्यो द्विजसत्तमः उन्मुच्य हृदयग्रन्थीन् शान्तो भिक्षुर्भून्मुनिः सचचार महिमेतां संयतात्मेन्द्रियानिलः भिक्षार्थं नगरग्रामान् संगो लक्षितो विशत् तं वै प्रवैशं भिक्षुम् अवधूतं सज्जनाः दृष्ट्वा पर्यभवन् भद्र बहुविभिः परिभूतिभिः केचित्त्रिवेणुं जग्रहुरेके पात्रं कमण्डलुं पीठं चैकेक्षसूत्रं च कन्थां चीराणि केचन प्रदाय च पुनस्तानि दर्शितान्याददुर्मुनेः अन्नं च भैक्षसम्पन्नं भुञ्जानस्य सरित्तटे मूत्रयन्ति च पापिष्ठाः स्त्रीवन्त्यस्य च मूर्धनि यत् वाचं वाचयन्ति ताडयन्ति न वक्ति चेत् तर्जयन्त्यपरे वाग्भिः स्तेनोऽयमिति वादिनः बध्नन्ति रज्जवातं केचिद् बध्यतामिति क्षिपन्ति केव जानन्त एष धर्मध्वजः सठः क्षीणवित्त इमां वृत्तिं गृहीत स्वजनोज्झितः अहो एष महासारो धृतिमान् गिरिराडिव मौनेन साधयत्
इत्यर्थं बकवद दृढनिश्चयः इत्येके विहसन्त्येनम् एके दुर्वातयन्ति च तं बन्धुर्निरुरुधुर्यथा क्रीडनकं द्विजम् एवं सभौतिकं दुःखं दैविकं दैहिकं च यत् भोक्तव्यमात्मनोदिष्टं प्राप्तं बुध्यत परिभूत इमां गाथाम् अगायत नराधमैः पातयद्भिः स्वधर्मस्थो धृतिमास्थाय सात्विकीं। श्री द्विज उवाच नायं जनो में सुख दुख हेतुर्न देवता आत्मा ग्रह कर्म कालाः नायं जनो में सुख दुख हेतुर्न देवता आत्मा ग्रह कर्म काला मनः परं कारणमामनन्ते संसारचक्रं परिवर्तयेद् यत् मनोगुणान् वै सृजते बलीयस्ततश्च कर्माणि विलक्षणानि शुक्लानि कृष्णान्यथ लोहितानि तेभ्यः सवर्णाः श्रुतयो भवन्ति अनीह आत्मा मनसा समीहता हिरण्मयो मतसख उद्विचष्टे मनः स्वलिंग परिग्रह्य कामान् जुषन्निबद्धो गुणसंगतोऽसौ दानं स्वधर्मो नियमो यमश्च श्रुतं च कर्माणि च सद्व्रतानि सर्वे मनोनिग्रहलक्षणान्तः परो हि योगो मनसः समाधिः समाहितं यस्य मनः प्रशान्तं दानादिभिः किं वद तस्य कृत्यम् असंयतं यस्य मनो विनश्यद् दानादिभिश्चेद् परं किमेभिः मनोवशेन्ये ह्यभवन् स्म देवा मनश्च नान्यस्य वशं समेति भीष्मो हि देवः सहसा सहीयान् युञ्जाद्वशे तं सही देवदेवः तं दुर्जयं शत्रुं सह्य वेगं मरुन्तुदं तन्विजित्य केचित् कुर्वन्ति सद्विग्रहमत्र मर्त्यैर्मित्राण्युदासीन रिपून् विमूढाः देहं मनोमात्रमिमं गृहीत्वा ममाहमित्यन्धधियो मनुष्याः एषोऽहं मन्यो अयमिति भ्रमेण दुरन्तपारे तमसि भ्रमन्ति जनस्तु हेतुः सुखदुःखयोश्चेत् किमात्मनश्चात्र हाभौमयो तत् जिह्वां क्वचित् सन्दशति स्वदद्भिः तद्वेदनायां कथमाय कुप्येत दुःखस्य हेतुर्यदि देवतास्तु किमात्मनस्तत्र विकारयोस्तत् यदङ्गमङ्गेन निहन्यते क्वचित् क्रुध्येत कस्मै पुरुषः स्वदेहे आत्मा यदि स्यात् सुखदुःख हेतुः किमन्यतस्तत्र निज स्वभावः न ह्यात्मनोऽन्यद् यदि तन्मृषा स्यात् क्रुध्येत कस्मान्न सुखं न दुःखं ग्रहानिमित्तं सुखदुःखयोश्चेत् किमात्मनोजस्य जनस्य ते वै ग्रहैर्ग्रहस्येव वदन्ति पीडां क्रुध्येत कस्मै पुरुषस्ततोऽन्यः कर्मास्तु हेतुः सुखदुःखयोश्चेत् किमात्मनस्तद्धि जडा जडत्वे देहस्त्वचित् पुरुषोऽयं सुपर्णः क्रुध्येत कस्मै न हि कर्ममूलं कालस्तु हेतुः सुखदुःखयोश्चेत् किमात्मनस्तत्र तदात्मकोशौ नाग्नेर्हि तापो न हिमस्य तत् स्यात् क्रुध्येत कस्मै न परस्य द्वन्द्वम् न केनचित् क्वापि कथञ्चनास्य द्वन्द्वोपरागः परतः परस्य यथाहमः संसृतिरूपिणः स्यात् देवं प्रबुद्धो न बिभेति भूतैः एवं प्रबुद्धो
यथाहमः संसृतिरूपिणः स्यात् एवं प्रबुद्धो न बिभेति भूतैः। एतां स आस्थाय परात्मनिष्ठा मध्यासितां पूर्वतमैर्महर्षिभिः। अहं तरिष्यामि दुरन्तपारं तमो मुकुन्दाङ्घ्रिनिषेवयैव। श्री भगवान उवाच निर्विद्य नष्टद्रविणो गतक्लमः प्रव्रज्य गां पर्यटमान इत्थं निराकृतो षड्भिरपि स्वधर्माद् अकम्पितो मुनिराह गाथाम्। सुख दुःख प्रदो नान्यः पुरुषस्यात्मविभ्रमः मित्रोदासीनरिपवः संसारस्तमसः कृतः। तस्मात् सर्वात्मना तात निग्रहाण मनोधिया मय्यावेशितया युक्त एतावान् योगसंग्रहः। य एतां भिक्षुणा गीतां ब्रह्मनिष्ठां समाहितः धारयन् श्रावयन् शृण्वन् द्वन्द्वैर्नैवाभिभूयते। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 23 अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ 24 अध्यायः। श्री भगवान उवाच अथ ते सम्प्रवक्ष्यामि सांख्यं पूर्वैर्विनिश्चितं यद् विज्ञाय पुमान् सद्यो जहेयाद् वैकल्पिकं भ्रमम् आसीज्ञानमथो ह्यर्थ एकमेवाविकल्पितं यदा विवेकनिपुणा आदौ कृतयुगे युगे तन्माया फलरूपेण केवलं निर्विकल्पितं वाङ्मनो गोचरं सत्यं द्विधा संभवद् बृहत् तयोरेकतरो ह्यर्थः प्रकृतिः सोभयात्मिका ज्ञानं त्वन्यतमो भावः पुरुषः सोऽभिधीयते तमो रजः सत्त्वमिति प्रकृतेर्भवन् गुणाः मया प्रक्षोभ्यमाणायाः पुरुषानुमतेन च तेभ्यः सम्भवत् सूत्रं महान् सूत्रेण संयुतः ततो विकुर्वतो जातो अहङ्कारो यो विमोहनः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिव्रत तन्मात्रेन्द्रियमनसां कारणं चिदचिन्मयः अर्थस्तन्मात्रिकाज्ञे तामसादिन्द्रियाणि च तैजसाद्देवता आसन् अनेकादश च वैकृतात् मया संचोदिता भावाः सर्वे संहत्यकारिणः अंडमुत्पादयामाशुर्ममायतनम् उत्तमं तस्मिन्नहं सम्भव मण्डे सलिलसंस्थितौ मम नाभ्यां भूत्पद्मं विश्वाख्यं तत्र चात्मभूः सोऽसृजतपसा युक्तो रजसा मदनुग्रहात् लोकान् सपालान् विश्वात्मा भूर्भुवः स्वरिति त्रिधा देवानामोक आसीत् सर्वभूतानां च भुवः पदं मर्त्यादीनां च भूर्लोकः सिद्धानां त्रितयात् परम् अधोऽसुराणां नागानां भूमेरोकोऽसृजत् प्रभुः त्रिलोक्यां गतयः सर्वाः कर्मणां त्रिगुणात्मनां योगस्य तपश्चैव न्यासस्य गतयो मलाः महर्जनस्तपः सत्यं भक्तियोगस्य मद्गतिः मया कालात्मना धात्रा कर्मयुक्तमिदं जगत् गुणप्रवाह एतस्मिन् नुन्मज्जति निमज्जति
अणुर्बृहत् कृशः स्थूलो यो यो भावः प्रसिद्ध्यति सर्वोऽप्युभयसंयुक्तः प्रकृत्या पुरुषेण च यस्तु यस्यादिरन्तश्च स वै मध्यं च तस्य सन् विकारो व्यवहारार्थो यथा तेजस पार्थिवाः यदुपादाय पूर्वस्तु भावो विकुरुते परम् आदिरन्तो यदा यस्य तत् सत्यमभिधीयते प्रकृतिर्यस्योपादानम् आधारः पुरुषः परः सतोऽभिव्यञ्जकः कालो ब्रह्म तत्त्रितयं त्वहम् सर्गः प्रवर्तते तावत् पौर्वापर्येण नित्यशः महान् गुणविसर्गार्थः स्थित्यन्तो यावदीक्षणं विरान्मया साध्यमानो लोककल्पविकल्पकः पञ्चत्वाय विशेषाय कल्पते भुवनैः सह अन्ने प्रलीयते मर्त्यम् अन्नं धानासु लीयते धाना भूमौ प्रलीयन्ते भूमिर्गन्धे प्रलीयते अप्सु प्रलीयते गन्ध आपश्च स्वगुणे रसे लीयते ज्योतिषिरसो ज्योतिरूपे प्रलीयते रूपं वायौ स च स्पर्शे लीयते सोऽपि चाम्बरे अम्बरं शब्दतन्मात्र इन्द्रियाणि स्वयोनिषु योनिर्वैकारिके सौम्ये लीयते मनसीश्वरे शब्दो भूतादिमप्येति भूतादिर्महति प्रभुः सलीयते महान् स्वेषु गुणेषु गुणवत्तमः ते व्यक्ते सम्प्रलीयन्ते तत्काले लीयते व्यये कालो मायामये जीव आत्मनि मय्यजे आत्मा केवल आत्मस्थो विकल्पापाय लक्षणः एवमन्वीक्षुमाणस्य कथं वैकल्पिको भ्रमः मनसो हृदि तिष्ठेत व्योम्निवार्कोदये तमः एष सांख्यविधिः प्रोक्तः संशयग्रन्थिभेदनः प्रतिलोमानुलोमाभ्यां परावरदृशां मया इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशे स्कन्धे चतुर्विंशो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ पंचविंशो अध्यायः। श्री भगवान उवाच गुणानां सम्मिश्राणां पुमानयेन यथा भवेत् तन्मे पुरुषवर्येदम् उपधारय संसतः समोदमस्ति तितिक्षा तपः सत्यं दया स्मृतिः तुष्टिस्त्यागो स्पृहा श्रद्धा हीर्यदयादिः स्वनिवृत्तिः काम ईहा मदस्तृष्णा स्तम्भ आशीर्भिदा सुखं मदोत्साहो यशः प्रीतिर्हास्यं वीर्यं बलोद्यमः क्रोधो लोभो नृतं हिंसा याञ्चा दम्भः क्लमः कलिः शोकमोहौ विषादार्ती निद्रासाभिरनुद्यमः सत्त्वस्य रजश्चैतास्तमश्चानुपूर्वशः वृत्तयो वर्णितप्रायः सन्निपातमथो शृणु सन्निपातस्त्वहमिति ममेत्युद्धवया मतिः व्यवहारः सन्निपातो मनोमात्रेन्द्रियाशुभिः धर्मे चार्थे च कामे च यदासौ परिनिष्ठितः गुणानां सन्निकर्षोऽयं श्रद्धा
विद्यारतिधनावहः प्रवृत्तिलक्षणे निष्ठा पुमान् यर्हि गृहाश्रमे स्वधर्मे चानुतिष्ठेत् गुणानां समितिर्हिषा पुरुषं सत्त्वसंयुक्तम् अनुमीयाच्छमादिभिः कामादिभिरजोयुक्तं क्रोधाद्यैस्तमसायुतम् यदा भजति मां भक्त्या निरपेक्षः स्वकर्मभिः तं सत्त्वप्रकृतिं विद्यात् पुरुषं स्त्रियमेव वा यदा आशास्य मां भजेत स्वकर्मभिः तं रजः प्रकृतिं विद्यात् धिं सामाशास्य तामसम् तं रजः प्रकृतिं विद्याधिं सामासास्य तामसं सत्त्वं रजस्तम इति गुणा जीवस्य नैव मे चित्तजायस्तु भूतानां यज्सज्जमानो निबध्यते यदेतरौ जयेत् सत्त्वं भास्वरं विशदं शिवं तदा सुखेन युज्येत धर्मज्ञानादिभिः पुमान् यदा जयेत्तमः सत्त्वं रजः सङ्गं भिदाचलं तदा दुःखेन युज्येत कर्मणा यशसा श्रिया यदा जयेद्रजः सत्त्वं तमो मूढं लयं जडं युज्येत शोकमोहाभ्यं निद्रया हिंसयाशया यदा चित्तं प्रसीदेत इन्द्रियाणां च निवृत्तिः देहे भयं मनोसङ्गं तत् सत्त्वं विद्धि मत्पदम् विकुर्वन् क्रियया चाधिर्निवृत्तिश्च चेतसां गात्रा स्वास्थ्यं मनोभ्रान्तं रज एतैर्निशामय सीदच्चित्तं विलीयेत चेतसो ग्रहणेक्षमं मनो नष्टं तमोग्लानिस्तमस्तदुपधारय एधमाने गुणे सत्त्वे देवानां बलमेधिते असुराणां च रजसि तमस्य युद्धव रक्षसाम् सत्त्वात् जागरणं विद्यात् रजसा स्वप्नम् आदिशेत् प्रश्वापं तमसा जन्तोस्तुरीयं त्रिषु सन्ततम् उपरि गच्छन्ति सत्त्वेन ब्राह्मणा जनाः तमसा धोध आमुख्यात् रजसान्तरचारिणः सत्त्वे प्रलीनाः स्वर्यान्ति नरलोकं रजोलया तमोलयास्तु निरयं यान्ति मामेव निर्गुणाः मदर्पणं निष्फलं वा सात्विकं निजकर्म तत् राजसं फलसङ्कल्पं हिंसा प्रायादि तामसं कैवल्यं सात्विकं ज्ञानं रजो वैकल्पिकं च यत् प्राकृतं तामसं ज्ञानं मन्निष्ठं निर्गुणं स्मृतम् वनं तु सात्विको वासो ग्रामो राजस उच्यते तामसं द्यूतसदनं मन्निकेतं तु निर्गुणं सात्विकः कारकुसङ्गी रागान्धो राजसः स्मृतः तामसः स्मृतिविभ्रष्टो निर्गुणो मदपाश्रयः सात्विकाध्यात्मिकी श्रद्धा कर्मश्रद्धा तु राजसी तामस्य धर्मीया श्रद्धा मतसेवायां तु निर्गुणा पथ्यं पूतमनायस्य तमाहार्यं सात्विकं स्मृतं राजसं चेन्द्रियपृष्ठं तामसं चार्तिदाशुचि सात्विकं सुखमात्मोत्थं विषयोत्थं तु राजसं
तामसं मोहदैन्योत्थं निर्गुणं मदपाश्रयं द्रव्यं देशः फलं कालो ज्ञानं कर्म च कारकः श्रद्धावस्था कृतिनिष्ठा त्रैगुण्यः सर्व एव हि सर्वे गुणमया भावाः पुरुषा व्यक्ताधिष्ठिताः द्रष्टं श्रुतमनुद्यातं बुद्ध्या वा पुरुषर्षभ एताः संसृतयः पुंसो गुणकर्म निबन्धना ये नेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते तस्माद् देहमिमं लब्ध्वा ज्ञानविज्ञानसम्भवं गुणसङ्गं विनिर्धूय मां भजन्तु विचक्षणाः निस्सङ्गो मां भजेद् विद्वान् अप्रमत्तो जितेन्द्रियः रजस्तमश्चाभिजयेत् सत्त्वसंसेवया मुनिः सत्त्वं चाभिजयेद्युक्तो नैरपेक्षेण शान्तधेः सम्पद्यते गुणैर्मुक्तो जीवो जीवं विहाय मां जीवो जीवविनिर्मुक्तो गुणैश्चाशयसम्भवैः मयैव ब्रह्मणा पूर्णो न बहिरनान्तरश्चरेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादश स्कन्धे पंचविंशो अध्यायः। बोल वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदं तुभ्यमेव समर्पयेत्। राधे राधे राधे।